ॐ जय श्री Mahagam Ganapataye Namaha. Om Namo Jai Sri Sita Rama. The slokas from Lord Sri Rama Pattabhishekam are very effective to achieve a job or to solve job or any issues for that matter. This is like a Sanjeevani mantram. Hence, let us try to hear the slokas from Lord Sri Rama Pattabhishekam from the sloka number 106 till 110 today and learn them. The text of these slokas are given in the description below. दशवर्षसहस्राणि दशवर्षशतानि च भ्रातृभिः सहितः श्रीमान् रामो राज्यमकारयत्। धन्यं यशस्यमायुष्यं राज्ञां च विजयावहम्। आदिकाव्यमिदं त्वार्षं पुरा वाल्मीकिना कृतं। यः पठेत् शृणुयाल्लोके नरः पापाद्विमुच्यते। पुत्रकामस्तु पुत्रान् वै धनकामो धनानि च लभते मनुजो लोके श्रुत्वा रामाभिषेचनं। महीं विजयते राजा रिपूंश्चाभ्यतिष्ठति राघवेन यथा माता सुमित्रा लक्ष्मणेन च भरतेनैव कैकेयी जीवपुत्रास्तदा स्त्रियः। ॐ नमो जय श्रीराम।